अथ एकोनषष्टितमः सर्गः। एतदाख्याय तत्सर्वं हनुमान् मारुतात्मजः। भूयः समुपचक्राम वचनं वक्तुमुत्तरम्। सफलो राघवोद्योगः सुग्रीवस्य च सम्भ्रमः। शीलमासाद्य सीताया मम च प्रवणं मनः। तपसा धारयेल्लोकान् क्रुद्धो वा निर्दहेदपि। सर्वथाति प्रवृद्धोऽसौ रावणो राक्षसाधिपः। तस्य तां स्पृशतो गात्रं तपसा न विनाशितं। न तदग्निशिखा कुर्यात् संस्पृष्टा पाणिना सति। जनकस्यात्मजा कुर्याद्यत्क्रोधकलुषीकृता। जाम्बवत्प्रमुखान् सर्वाननुज्ञाप्य महाहरीन्। अस्मिन्नेवं गते कार्ये भवतां च निवेदिते। न्याय्यं स्म सह वैदेह्याद्द्रष्टुं तौ पार्थिवात्मजौ। अहमेकोऽपि पर्याप्तः स राक्षसगणां पुरीं। तां लङ्कां तरसा हन्तुं रावणं च महाबलं। किं पुनः सहितो वीरैर्बलवद्भिः कृतात्मभिः। कृतास्त्रैः प्लवगैः शूरैर्भवद्भिर्विजयैषिभिः। अहं तु रावणं युद्धे ससैन्यं सपुरःसरम्। सह पुत्रं वधिष्यामि सहोदरयुतं युधि। ब्राह्ममैन्द्रं च रौद्रं च वायव्यं वारुणं तथा। यदि शक्रजितोऽस्त्राणि दुर्निरीक्ष्याणि संयुगे। तान्यहं विधमिष्यामि निहनिष्यामि राक्षसान्। भवतामभ्यनुज्ञातो विक्रमो मे रुणद्धितं। मया तुला विसृष्टा हि शैलवृष्टिर्निरन्तरा। देवानपि रणे हन्यात् किं पुनस्तान्निशाचरान्। सागरोऽप्यति याद्वेलां मन्दरः प्रचलेदपि। न जाम्बवन्तं समरे कम्पयेदरिवाहिनी। सर्वराक्षससङ्घानां राक्षसाये च पूर्वकाः। अलमेको विनाशाय वीरो वालिसुतः कपिः। पनसस्योरुवेगेन नीलस्य च महात्मनः। मन्दरोऽपि विशीर्येत किं पुनर्युधि राक्षसाः। सदेवासुरयक्षेषु गन्धर्वो रगपक्षिषु। मैन्दस्य प्रतियोद्धारं शंस तद्विविदस्य वा। अश्विपुत्रौ महाभागा वेतौ प्लवगसत्तमौ। एतयोः प्रतियोद्धारं न पश्यामि रणाजिरे। पितामहवरोत्सेकात् परमं दर्पमास्थितौ। अमृतप्राशिना वेतौ सर्ववानरसत्तमौ। अश्विनोर्माननार्थं हि सर्वलोकपितामहः। सर्वावध्यत्वमतुलमनयोर्दत्तवान् पुरा। वरोत्सेकेन मत्तौ च प्रमथ्यमहतीं च मूं। सुराणामृतं वीरौ पीतवन्तौ प्लवङ्गमौ। एतावेव हि संक्रुद्धौ सवाजिरथकुञ्जरां। लङ्कां नाशयितुं शक्तौ सर्वे तिष्ठन्तु वानराः। मयैव निहता लङ्का दग्धा भस्मीकृता पुनः। राजमार्गेषु सर्वत्र नाम विश्रावितं मया। जयत्यतिबलो रामो लक्ष्मणश्च महाबलः। राजा जयति सुग्रीवो राघवेणाभिपालितः। अहं कोसलराजस्य दासः पवनसम्भवः। हनुमानिति सर्वत्र नाम विश्रावितं मया। अशोकवनिका मध्ये रावणस्य दुरात्मनः। अधस्ताञ्छिंशपावृक्षे साध्वी करुणमास्थिता। राक्षसीभिः परिवृता शोकसन्तापकर्षिता। मेघलेखा परिवृता चन्द्रलेखेव निष्प्रभा। अचिन्तयन्ती वैदेही रावणं बलदर्पितं। पतिव्रता च शुश्रोणी अवष्टब्धा च जानकी। अनुरक्ता हि वैदेही रामं सर्वात्मना शुभा। अनन्यचित्ता रामे च पौलोमीव पुरन्दरे। तदेकवासः संवीता रजोध्वस्ता तथैव च। शोकसन्तापदीनाङ्गी सीता भर्तृहिते रता। सा मया राक्षसी मध्ये तर्ज्यमाना मुहुर्मुहुः। राक्षसीभिर्विरूपाभिर्दृष्टा हि प्रमदा वने। एकवेणीधरा दीना भर्तृचिन्तापरायणा। अधशय्या विवर्णाङ्गी पद्मिनीव हिमागमे। रावणाद्विनिवृत्तार्थामर्तव्यकृतनिश्चया। कथं चिन्मृगशापाक्षी विश्वासमुपपादिता। ततः सम्भाषिता चैव सर्वमर्थं च दर्शिता। रामसुग्रीवसख्यं च श्रुत्वा प्रीतिमुपागता। नियतः समुदाचारो भक्तिर्भर्तरि चोत्तमा।
यन्नहंति दशग्रीवं समहात्मा दशाननः निमित्तमात्रं रामस्तु वधे तस्य भविष्यति सा प्रकृत्यैव तन्वंगी तद्वियोगाच्च कर्षिता प्रतिपत्पाठशीलस्य विद्येव तनुतां गता एवमास्ते महाभागा सीता शोकपरायणा यदत्र प्रतिकर्तव्यं तत्सर्वमुपपद्यताम्। ॐ इत्यार्षे श्रीमद्रामायणे वाल्मीकीये आदिकाव्ये चतुर्विंशतिसहस्रिकायां संहितायां सुंदरकांडे अनन्तरकार्यप्ररोचनं नाम एकोनषष्टितमः सर्गः। ॐ